आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् आख्याहि मे को भवानुग्ररूपः आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देववरप्रसीद नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्त विज्ञातुमिच्छामि भवन्तमाद्यम् नहि प्रजानामि तव प्रवृत्तिं नहि प्रजानामि तव प्रवृत्तिम् आख्याहिमेको भवानुग्ररूपः नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिम्